प्यारे भक्तों, आज शनिवार का दिन सप्ताह का सबसे अहम दिन माना जाता है, क्योंकि शनिवार का दिन कर्म फलदाता, कलयुग के न्याय देवता भगवान शनिदेव जी और प्रभु श्री राम के अनन्य भक्त हनुमान जी महाराज का दिन माना गया है। प्यारे भक्तों, जिस तरह से हम लोगों में अलग अलग काम बटे हुए हैं, उसी तरह से सभी देवी देवताओं के भी अलग अलग काम बटे हुए हैं। जैसे धन की देवी माता लक्ष्मी हैं, वहीं विघ्न और संकट को हरने वाले भगवान गणेश जी और हनुमान जी हैं। तो जगत का पालनहार करने वाले भगवान विष्णु जी हैं। तो सृष्टि के रचयिता भगवान ब्रह्मा जी हैं। विद्या और ज्ञान की देवी माता सरस्वती जी हैं। उसी तरह से मानव जैसे कर्म करता है, उसको वैसा ही फल प्रदान करने वाले शनिदेव जी हैं। प्यारे भक्तों, शनिदेव जी का कार्य ऐसा है कि अगर वह नाराज हो गए तो आपको कोई भी देवी देवता बचा नहीं सकता है। आप चारों तरफ से समस्याओं से घिर जाओगे। जहां हाथ डालोगे काम बनते बनते बिगड़ जाएगा। बिना किसी वजह के भाग दौड़ बनी रहेगी। बीमारी से पीड़ित रहोगे। मानव जीवन की यह दुर्दशा तभी होती है जब व्यक्ति के ऊपर शनिदेव जी नाराज होते हैं। इसीलिए शनिदेव जी को प्रसन्न रखना अति आवश्यक है। शनिदेव जी प्रसन्न रहेंगे तो आपके सभी कार्य सिद्ध होते जाएंगे। बीमारियां छूमंतर हो जाएंगी। धंधा व्यापार में प्रतिदिन वृद्धि होगी। आप जहां भी हाथ लगा दोगे वहां का लोहा भी सोना बन जाएगा। कहने का तात्पर्य यह है कि आपकी चारों तरफ यश कीर्ति फैलेगी। खूब मान सम्मान होगा। नौकरी या राजनीति में उच्च पद प्राप्त होगा। लेकिन यह सब तभी संभव होगा जब आपके ऊपर कलयुग के न्याय देवता, कर्म फलदाता भगवान शनिदेव जी प्रसन्न हों। प्यारे भक्तों, शनिदेव जी को प्रसन्न करना अत्यंत सरल है। बस आपको शनिवार के दिन शनिदेव जी के महामंत्र का 108 बार जाप या श्रवण करना है। अगर आप जाप करने में असमर्थ हैं तो अपने मोबाइल पर चलाकर इस महामंत्र को पूरा एक माला यानी 108 बार सुने। आपके दिन बदलने में देर नहीं लगेगी। आपको शनिदेव जी रंक से राजा बना देंगे। प्यारे भक्तों, आज हम आपको भगवान शनिदेव जी के जिस महामंत्र को बताने वाले हैं, वह महामंत्र भगवान शनिदेव जी का सबसे शक्तिशाली मंत्र माना जाता है। प्यारे भक्तों, आइए शनिदेव जी महाराज के इस महामंत्र को कम से कम 108 बार सुन लेते हैं। लेकिन उससे पहले सभी भक्तों से एक छोटा सा निवेदन है। वीडियो पसंद आए तो दिल से एक लाइक करिएगा और इसी तरह के कल्याणकारी वीडियो आगे भी देखने के लिए हमारे चैनल मंत्र की विद्या को सब्सक्राइब करके कमेंट में जय शनिदेव जी जरूर लिखें। प्यारे भक्तों, महामंत्र कुछ इस प्रकार है। ओम शमाग्निभिः करच्छनः स्तपन्त शूर्ये शंवातो वा त्वरपा अपास्निधाः। ओम शमाग्निभिः करच्छनः स्तपन्त शूर्ये शंवातो वा त्वरपा अपास्निधाः। ओम शमाग्निभिः करच्छनः स्तपन्त शूर्ये शंवातो वा त्वरपा अपास्निधाः। ओम शमाग्निभिः करच्छनः स्तपन्त शूर्ये शंवातो वा त्वरपा अपास्निधाः। ओम शमाग्निभिः करच्छनः स्तपन्त शूर्ये शंवातो वा त्वरपा अपास्निधाः। ओम शमाग्निभिः करच्छनः स्तपन्त शूर्ये शंवातो वा त्वरपा अपास्निधाः। ओम शमाग्निभिः करच्छनः स्तपन्त शूर्ये शंवातो वा त्वरपा अपास्निधाः। ओम शमाग्निभिः करच्छनः स्तपन्त शूर्ये
संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः
ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये
संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिकरच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिकरच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः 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 स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः
ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्त शूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः
स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः
ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये
संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ
समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये
संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ समाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः।
ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्त सूर्ये
संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिः करच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः
ॐ शमाग्निभिकरच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः ॐ शमाग्निभिकरच्छनः स्तपन्ते सूर्ये संवातो वा त्वरपा अपास्निधाः।